हैंड ऑफ गॉड अर्थात भगवतो हस्तः पदकंदुक क्रीडा जगतः तादृशो गोलंकः यः वर्तते कुख्यातः युगपदेव परम सुख्यातोपि केन न श्रुतं स्यात् तद् विश्रुत गोलंक विषये। दर्शकाः वयं संस्मारयामः डिएगो माराडोना नाम ध्येयं प्रसिद्धं ऐन्द्रजालिकं पदकंदुक क्रीडायाः क्रीडकचरम्। आसीदसौ षडशीत्यधिकैकोनविंशतिशततमाब्दे क्रीडिता पदकन्दुक विश्वचषक प्रतियोगितायाः उपान्त्यचक्रपूर्ववर्तिनी स्पर्धा। सङ्घट्टश्चासीत् इङ्ग्लैण्ड् अर्जेण्टीना इत्येतयोर्दलयोः। इयमेव आसीत् सा स्पर्धा या डियेगो माराडोनां प्रादात् सार्वकालिकीम् अक्षयां कीर्तिम्। अत्रैव पदकन्दुकक्रीडायाः इतिहासे अभवत् अतिशयेन विवादास्पदगोलाङ्कः। एनमेव व्यवहृतवन्तः जनाः हैंड ऑफ गॉड अर्थात भगवतो हस्तः इत्येतेन शब्देन। अस्यामेव स्पर्धायां विहितस्तेन गोलांकः अपरः अविस्मरणीयः यं वदन्ति जनाः गोल ऑफ द सेंचुरी अर्थात शताब्दीकं गोलांकम्। डिएगो माराडोना असौ स्वनामधन्यः पदकन्दुक क्रीडायाः चपलः क्रीडकः। तेन न केवलं स्वक्रीडा कौशल्यमेव प्रस्तुतम् अपि तु विश्वस्मिन् विश्वे पदकन्दुकक्रीडायाः प्रसिद्धस्वरूपमपि प्रदर्शितम्। वस्तुतः क्रीडायाम् अस्यां यदि स्निह्यन्ति जनास्तर्हि एतत् कारणभूतं स्वयं माराडोना चापल्यमेव। तदीयकौटुम्बिकम् आरम्भिकं जीवनमासीत् विपन्नतामयम्। अत एव सम्पन्नता साधनाय समुद्यतः माराडोना अदर्शयत् स्वीयाम् असाधारणीं क्रीडा प्रतिभाम्। द्व्यशीत्यधिकैकोनविंशतिशततमाब्दीक्यां पदकन्दुक विश्वचषक प्रतियोगितायाम् असावतीर्णः प्रथमवारं, यत्र केवलं गोलाङ्कद्वयमेव समर्जितुं समर्थो भवत् असौ। तदीयं दलम् उपान्त्यचक्रेऽपि प्राविशत्। तस्मिन् विश्वासप्रवेशोऽप्ययं भूतः यत् तदीये दले विश्वविजेतृपदमाप्तुम् अस्त्येव सामर्थ्यम् इति। षट्षष्ट्यधिकैकोनविंशतिशततमाब्दीकी विश्वचषकस्पर्धा तु माराडोना नामा प्लुतैव सिद्धा। असौ अर्जेण्टीनादलीयो नायको भूत्वा विश्वजेतृनायकत्वमपि तत्र समार्जयत्। तेन पञ्चगोलाङ्काः विहिताः। पञ्चगोलाङ्कसमर्जने चात्र साहाय्यमपि उपकल्पितं साक्षात् तेन। अत एवासौ सभाजितस्तदा प्रतियोगितायाः श्रेष्ठक्रीडकरूपेण प्रतिष्ठितपदकेन गोल्डन् बाल् अवार्ड् इत्येतेनापि। एवं न तदीये देशे एव अपि तु निखिलजगत्येव डिएगो डिएगो इत्येतन्नाम अभिभवत् गुञ्जितं भृशम्। असौ तात्कालिकोऽभवत् सर्वप्रियः प्रसिद्धः जनोऽपि। ततस्तेन सप्तनवत्यधिकैकोनविंशतिशततमाब्दीके स्वजन्मदिवसावसरे पदकन्दुकक्रीडातः गृहीतः सन्न्यासः। आधुनिकान् मेस्सी रोनाल्डो नेमर् सदृशान् सम्प्रेर्य एव क्रीडायाम् अस्याम् असौ प्रशिक्षकपदमपि न्यभालयत्। विगते नवम्बर मासिके अहनि हृद्गतिरोधकारणात् असौ विद्युदिव तीव्रतया स्वकौशल प्रदर्शकः नक्षत्रं भवितुमेव दिवं प्रयातः। कन्दुकं प्रति तदीयाद्भुतं चापल्यं संस्मर्य समर्प्यते वार्तावलीयोऽयं संस्कृत श्रद्धाञ्जलिः। रजा तौसिफ नारायण दत्तमिश्र विहितं वार्तावली वृत्तं डीडी न्यूज़।